జై శ్రీరామ్ శ్రీరామ భుజంగ ప్రయాత స్తోత్రం ఈ స్తోత్రాన్ని శ్రీ ఆదిశంకరాచార్యులు రచించారు ఈ స్తోత్రం శ్రీరాముని మహిమను తత్వాన్ని భక్తిని మరియు ఆయన దివ్య స్వరూపాన్ని అద్భుతంగా వర్ణిస్తుంది శ్రీరాముని తారక స్వరూపంగా వర్ణిస్తూ ఆయన నామస్మరణే మోక్షాన్ని ప్రసాదించగలదని ఈ స్తోత్రం చెబుతుంది సచ్చిదానంద స్వరూపుడిగా శ్రీరాముని వర్ణిస్తూ ఆయనను ధ్యానించడం ద్వారా మనస్సు శుద్ధి చెందుతుంది భక్తితో ఈ స్తోత్రాన్ని పఠించేవారు రాముని అనుగ్రహాన్ని పొందుతారు స్వయం రామచంద్ర సధన్య అనే పదం దీనిని బలంగా తెలియజేస్తుంది యముడు సమీపించినప్పుడు రాముడు తన స్వరూపాన్ని ప్రదర్శించి భక్తుడిని రక్షిస్తాడని ఈ స్తోత్రం వివరిస్తుంది శ్రీరాముడు విశ్వకర్త విశ్వహర్త విశ్వభోక్త విశ్వమాతృ విశ్వపితృ అని వర్ణిస్తూ ఆయన సర్వాంతర్యామిగా స్థాపించబడ్డారు శ్రీరాముని యొక్క ఈ స్తోత్రాన్ని పఠించడం వల్ల భయాలు తొలగిపోతాయి మనస్సు ప్రశాంతంగా ఉంటుంది శరణాగతి భావన పెరుగుతుంది రామనామ మహిమను అనుభవించగలుగుతారు మరణ సమయంలో రామనామం జపించడం మోక్షాన్ని ప్రసాదించగలదని ఈ స్తోత్రం స్పష్టం చేస్తుంది భక్తితో శ్రద్ధతో శ్రీరాముని స్తోత్రాన్ని పఠించండి రాముల వారి అనుగ్రహం సంపూర్ణంగా కలుగుతుంది श्रीरामभुजङ्गप्रयातस्तोत्रं विशुद्धं परं सच्चिदानन्दरूपं गुणादारमादारहीनं वरिण्यं महन्तं विभान्तं गुहन्तं गुणान्तं सुकान्तं स्वयं धाम रामं प्रपद्ये शिवं नित्यमेकं विभुं तारकाख्यं सुखाकारमाकारशून्यं सामान्यं महेशं कलेशं सुरेशं परेशं नरेशं निरीशं महेशं प्रपद्ये यदा वर्णयत्कर्णमूले तकाले शिवो राम रामेति रामेति काश्याम् तदेकं परं ब्रह्मरूपम् भजेहं भजेहं भजेहं। भजेहम् भजे भजे महारत्नपीठे शुभे कल्पमूले सुखासीनमादित्यकोटिप्रकाशम् सदा जानकीलक्ष्मणोपेतमेकं सदा रामचन्द्रं भजेहं भजेहं क्वणद्रत्नमञ्जीरपादारविन्दम् लसन्मेखलाचारुपीताम्बराढ्यं महारत्नहरोलसत् कौस्तुभाङ्गम् नदं चरीमञ्जरी लोलमालम् लसच्चन्द्रिकास्मेरशोणाधराभं समुद्यत्पतङ्गेन्दुकोटिप्रकाशम् न मत् ब्रह्म रुद्रादिकोटिरत्ना फरत्कान्तिनीराजनाराधिताङ्ग्रीम् पुरः प्राञ्जलीनाञ्जनेयातिभक्तान् स्वचिन्मुद्रया भद्रया बोधयन्तम् भजेहं भजेहं सदा रामचन्द्रम् त्वदन्यं न मन्ये न मन्ये न मन्ये यदा मत्समीपं कृतान्तः समेत्य तदा विष्करोषि त्वदीयं स्वरूपम् सदा दण्डभाणम् निजे मानसे मन्दिरे सन्निधेहि प्रसीद प्रीसीद प्रभो रामचन्द्र ससौमित्रिणा कैकयीनन्दनेन कै स्वशक्त्यानुभक्त्या च संसेव्यमाना स्वभक्ताग्रगण्यैः कपिष्मैर्महेशैकैरनेकैश्च राम रामप्रसीदा नमस्ते नमोऽस्विश रामप्रसीदा प्रेशाधि प्रेशाधि प्रकाशं प्रभो मा त्वमेवासि दैवं परं सुचैतन्यमे सुचैतन्यमेतद्वधन्यं न मन्ये यतो भूतमेयं वियाद्वायु तेजो। जलोर्व्याधिकार्यं चरं चाचरं च नमः सच्चिदानन्दरूपाय तस्मै नमो देवदेवाय रामाय तुभ्यं नमो जानकीजीवितेशाय तुभ्यम् नमः पुण्डरीकायताक्षाय तुभ्यम् नमो भक्तियुक्तानुरक्ताय नमः पुण्यपुञ्जैकलभ्याय तुभ्यम् नमो वेदवेध्याय छाध्याय पुंसे नमः सुन्दरायेन्दिरावल्लभाय नमो विश्वकर्त्रे नमो विश्वहर्त्रे नमो विश्वभोक्त्रे नमो विश्वमात्रे नमो विश्वनेत्रे नमो विश्वजेत्रे नमो विश्वपित्रे नमो विश्वमात्रे नमस्ते नमस्ते समस्तप्रपञ्च प्रभोगप्रयोगप्रमाणप्रवीणा मदीयं मनस्त्वत्पदद्वं वसेवम् विदातुं प्रवृत्तं सुचैतन्यसिद्ध्यै शिलापि त्वदं गृक्षमासङ्गिरेणु प्रसादाद्धिचैतन्यमाधत्तरामा नरत्वत्पदद्वन्द्वा सेवाविदानात् स चैतन्यमेतीति चित्रमत्रा पवित्रं चरित्रं विचित्रं त्वदीयम् नराये स्मरन्त्यन्वहं रामचन्द्र भवन्तं भवान्तं भरन्तं भजन्तो लभन्ते कृतान्तं न पश्यन्त्यतोन्ते सपुण्य शरण्यो ममायम् नरो वेदयो देवचूडामणिं त्वां सदाकारमेकं चिदानन्दरूपम् मनोवागगम्यं परं धाम राम प्रचण्डप्रतापप्रभावापि भूता प्रभूतारिवीरा प्रभो रामचन्द्र बलं ते कथं वर्ण्यतेतीव बाल्ये यतो कण्डिचण्डीशको दण्डदण्डम् दंड़ दशग्रीवमुग्रं सपुत्रं समित्रं सरिद्दुर्घमध्यस्तरक्षो गणेशम् भवन्तं विना रामवीरो नरो वा सुरो वामरो वा जयेत्कस्त्रिलोक्यां सदा राम रामेति रामामृतं ते सदा राममानन्दनिष्यन्दकन्दम् पिभन्तं नमन्तं सुदन्तं हसंतं हनोमन्तमन्तर्भजितं नितान्तम् सदा राम रामेति रामामृतं ते सदा राममानन्दनिश्यं दकन्दम् पिबन्नन्वहं नन्वहं नैव मृत्योर्बिभीमिप्रसादासादात्तवैव असीतासमेतैरकोदण्डभूषै सौमित्रिवन्द्यैरचण्डप्रतापैः अलङ्केशकालैरसुग्रीवमित्रैर् रामाभिधेयैरलं दैवतैर्नः अवीरसनस्तैरचिन्मुद्रिकाढ्यैर्भक्ताञ्जनेयादितत्त्वप्रकाशैः मन्दारमूलैरमन्दारमालैर् रामाभिधेयैरलं दैवतैर्नः असिन्धुप्रिकोपैरवन्द्याप्रतापैर्भन्धुप्रयाणैरमन्दस्मिताढ्यैः अदण्डप्रवासैरकण्डप्रबोधैर् रामाभिधेयैरलं दैवतैर्नः हरे रामसीतापते रावणारे करारे मुरारे सुरारे परेति लपन्तं नयन्तं सदा कालमेवं शेषबन्धो नमस्ते सुमित्रा सुपुत्रापि वन्द्या नमस्ते सदा कैकयीनन्दनेढ्या कै नमस्ते सदा वानराधीशवन्द्या नमस्ते नमस्ते सदा रामचन्द्र प्रसीदप्रसीदप्रचण्डप्रतापा प्रसीद प्रसीदप्रचण्डारिकाला प्रसीद प्रसीदप्रपन्नानुकम्पिन् प्रसीद प्रभो रामचन्द्र भुजङ्गप्रयातं परं वेतसारम् मुधा रामचन्द्रस्य भक्त्या च नित्यम् पठन् सन्ततं चिन्तयान् सन्तरिङ्गे स एव स्वयं रामचन्द्रः सदन्यः इति श्रीशङ्कराचार्यकृतं श्रीरामभुजङ्गप्रयातस्तोत्रं सम्पूर्णं ना वीडियो का मते लैक् चेण्डि शेर् चेण्डि సబ్స్క్రైబ్ చేయండి నా ఛానల్ గ్రోత్కి సపోర్ట్ చేయండి జై శ్రీరామ్ అని కామెంట్ చేయండి